श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये उत्तरकाण्डे सप्तचत्वारिंशः सर्गः। लक्ष्मणेन रामाज्ञानिवेदनम्। अथ नावं सुविस्तीर्णां नैषादीं राघवानुजः आरुरोह समायुक्तां पूर्वम् आरोप्य मैथिलीम्। सुमन्त्रं चैव सरथं स्थीयतामिति लक्ष्मणः उवाच शोकसन्तप्तः प्रयाहीति च नाविकम्। ततस्तीरम् उपागम्य भागीरथ्याः स लक्ष्मणः उवाच मैथिलीं वाक्यं प्राञ्जलिर्बाष्पसम्प्लुतः। हृद्गतं मे महच्छल्यं यस्मादार्येण धीमता अस्मिन् निमित्ते वैदेही लोकस्य वचनीकृतः। श्रेयो हि मरणं मेद्य मृत्युर्वा यत्परं भवेत् न चास्मिन्नीदृशे कार्ये नियोज्यो लोकनिन्दिते। प्रसीद च न मे पापं कर्तुम् अर्हसि शोभने इत्यञ्जलिकृतो भूमौ निपपात स लक्ष्मणः। रुदन्तं प्राञ्जलिं दृष्ट्वा काङ्क्षन्तं मृत्युमात्मनः मैथिली भृशसंविघ्ना लक्ष्मणं वाक्यमब्रवीत्। किमिदं नावगच्छामि ब्रूहि तत्त्वेन लक्ष्मण पश्यामि त्वां न च स्वस्थम् अपि क्षेमं महीपतेः। शापितोऽसि नरेन्द्रेण यत्त्वं सन्तापमागतः तद्ब्रूयाः सन्निधौ मह्यम् अहमाज्ञापयामि ते। वैदेह्या चोद्यमानस्तु लक्ष्मणो दीनचेतनः अवाङ्मुखो बाष्पकलं वाक्यमेतदुवाचः। श्रुत्वा परिषदो मध्ये ह्यपवादं सुदारुणं पुरे जनपदे चैव त्वत्कृते जनकात्मजे रामः सन्तप्तहृदयः मां निवेद्य गृहं गतः। न तानि वचनीयानि मया देवि तवाग्रतः यानि राज्ञा हृदि न्यस्तान्यमर्षात् पृष्ठतः कृतः। सा त्वं त्यक्ता नृपतिना निर्दोषा मम सन्निधौ पौरापवादभीतेन ग्राह्यं देवि न तेऽन्यथा। आश्रमान्तेषु च मया त्यक्तव्या त्वं भविष्यसि राज्ञः शासनमाज्ञाय तवेदं किल दौहृदम्। तदेतज्जाह्नवीतीरे ब्रह्मर्षीणां तपोवनं पुण्यं च रमणीयं च मा विषादं कृथाः शुभे। राज्ञो दशरथस्येष्टः
पितुर्मे मुनिपुङ्गवः सखा परमको विप्रः वाल्मीकिः सुमहायशाः। पादच्छायाम् उपागम्य सुखमस्य महात्मनः उपवासपरैकाग्रा वसत्वं जनकात्मजे। पतिव्रतात्वम् आस्थाय रामं कृत्वा सदा हृदि श्रेयस्ते परमं देवी तथा कृत्वा भविष्यति इति आर्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये उत्तरकाण्डे 47 सर्गः।